परामृश्यमानः अभावज्ञानं जनयेत् ह्यस्तन इव धूमः विनष्टोऽपि सम्प्रति स्मर्यमाणः ह्यस्तन अग्निज्ञानं। तत्र इदं प्राभाकरमतम् अस्माभिः अनुद्यते। प्राभाकरैः एवम् उक्तमस्ति, घटः यदा गृह्यते तदानीं प्राक्कालीन अभावज्ञानं कथं सम्भवति? प्राक्कालीन अभावः प्रमा विषयः इति भवता उच्यते। प्राक्कालीन अभावः कथं प्रमा विषयः भवति? तत्र प्रमाणाभावः किल कारणं। प्रमाणं तु अस्ति किल, प्रमाणं इत्यनेन प्रमा उच्यते। घटज्ञानं तु अस्ति किल इति प्रश्नः। घटज्ञाने वर्तमाने घटज्ञानाभावेन प्राक्कालीनः अभावः कथं वक्तुं शक्यते? प्राक्कालीन अभावः कथं प्रत्येतुं शक्यते इति प्रश्नः। तत्र उपपादनं ह्यः कृतम्। इदानीं वदति प्रमाणाभावः नाम घटज्ञानाभावः प्राक्कालीनः, सः इदानीं नास्ति। इदानीं घटज्ञानमेव अस्ति। घटज्ञानं भवति चेत् घटज्ञानाभावरूप अनुपलब्धिः नास्ति। एवं प्राक्कालीनः घटाभावः कथं ज्ञातुं शक्यते इति प्रश्नः तिष्ठति। तत्र वदति सत्यं प्रमाणज्ञान अभावः पूर्वम् आसीत्। इदानीं घटज्ञानं जातं चेत् प्रमाणज्ञानाभावः गतः। ज्ञानं तु अस्ति किल इति किल भवता पृष्टम्। अस्तु, तथापि पूर्वं घटज्ञानाभावः आसीत् किल, सः घटज्ञानाभावः इदानीं स्मर्यते। इदानीं घटज्ञानम् अस्ति चेदपि पूर्वं घटज्ञानं नासीत् इति स्मर्यते इति स्मर्यमाणः घटज्ञानाभावः घटाभावज्ञानं प्रति कारणं। प्राक्कालीनः यः घटाभावः तज्ज्ञानं प्रति कारणम् इति चेत् ह्यस्तन, तत्र उदाहरणं वदति, ह्यस्तन धूमः विनष्टोऽपि सम्प्रति स्मर्यमाणः ह्यस्तन अग्निं ज्ञापयति। कुत्रचित् गच्छति, तत्र भित्तौ श्यामता दृश्यते, ह्यः अत्र धूमः आसीत् इति अनेन अनुमीयते अथवा अनेन स्मर्यते। ह्यस्तनधूमयं दृष्टवान् चेत् ह्यस्तनधूमेन ह्यस्तनवह्निः यथा अनुमीयते तद्वत् स्मर्यमाणेन घटज्ञानाभावेन घटाभावः अनुमीयते इति चेत् तत्र वदति भवता अनुपलब्धेः ज्ञापकत्वम् उच्यते वा? ज्ञायमानतया अनुपलब्धिः कारणं चेत् बहुदुक्तं मया स्वीक्रियते। यदि प्रमाणाभावः ज्ञायमानतया मेयाभावं साधयेत्, यथा लिंगं ज्ञायमानं सत् लिंगिनं ज्ञापयति, धूमः ज्ञातश्चन् वह्नेः अनुमापकः, अत्रापि घटज्ञानाभावः प्राक्कालीनः स्मर्यमाणः घटाभावज्ञानं जनयति इत्युक्तौ तर्हि घटाभावः अनुमीयते इति भवति। अस्माभिः स्वतः न च तथा संभवति। अनवस्था प्रसंगात् घटज्ञानाभावः ज्ञातश्चन् घटाभावज्ञानं जनयति चेत् घटज्ञानाभावस्य ज्ञानं प्रति अन्या अनुपलब्धिः कारणं। घटज्ञानाभावोऽपि कश्चित् अभावः किल, सः ज्ञातः इत्युक्तौ केन ज्ञातः? घटज्ञान अनुपलब्ध्या घटज्ञानाभावः ज्ञातः इति वक्तव्यम्। घटज्ञान अनुपलब्धिः ज्ञाता वा न वा? घटज्ञान अनुपलब्धिः यदि ज्ञाता तर्हि पुनः घटज्ञान अनुपलब्धिः यदि ज्ञाता इत्युच्यते तर्हि घटज्ञान अनुपलब्धिः ज्ञाता चेत् घटज्ञान उपलब्धि अभावः कथं ज्ञातः? घटज्ञान उपलब्धेः ज्ञानाभावेन ज्ञातः। एवं अनवस्था भवति। न च तथा संभवति अनवस्था प्रसंगात्। प्रमेयाभावं हि ज्ञातुं प्रमाणाभावः ज्ञातव्यः। प्रमेयाभावं घटाभावं ज्ञातुं प्रमाणाभावः घट अनुपलब्धि ज्ञानं
प्रमाणाभावः घटानुपलब्धिः ज्ञातव्यः ज्ञातव्या सोऽपि च घट अनुपलब्धिश्च अभावत्वात् अन्येन अभावज्ञानेन ज्ञातव्यः घट अनुपलब्धिः घट उपलब्धि अभावज्ञानेन ज्ञातव्यः एवम् अनवस्था भवति सोऽपि अन्येन इति न जन्मसहस्रेणापि घटाभावः अवधार्येत पुनः वदामि वा इदं तु नैयायिकादिभिरपि उच्यमानं दूषणं घट घटाभाव ज्ञानं प्रति घट अनुपलब्धि ज्ञानं कारणं घट अनुपलब्धि ज्ञानं प्रति घटोपलब्धि ज्ञानाभावः घटोपलब्धि ज्ञानाभाव ज्ञानं कारणं घटोपलब्धि ज्ञानाभाव ज्ञानं प्रति घटोपलब्धि ज्ञान अनुपलब्धि ज्ञानं कारणम् एवं रीत्या गम्यते चेत् अनवस्था भवति अतः प्रमीयमाणस्य सत्तामात्रेणैव प्रमाणाभावः अभावज्ञानम् उत्पादयति नेत्रादिवत् इति अङ्गीकर्तव्यम् एवञ्च सत्तामात्रेणैव प्रमाणाभावः अभावज्ञानम् उत्पादयति इति स्वीकर्तव्यम् अनुपलब्धिः सत्तामात्रेण हेतुः इति स्वीकर्तव्यम् नेत्रादिवत् अस्माभिः नेत्राभ्यां किमपि ज्ञायते नेत्राभ्याम् अस्माभिः किमपि ज्ञायते नेत्रम् अस्माभिः ज्ञायते वा नेत्रं न ज्ञायते यदा यदा पदार्थान् पश्यति एकवारं पूर्वं नेत्रे पश्यति वा अतः प्रमीयमाणस्य घटस्य कथं प्राक्कालीन अभाव प्रमितिरिति वक्तव्यम् अतः प्रमीयमाणस्य घटस्य कथं प्राक्कालीन अभाव प्रमितिः अयं प्रश्नः प्राभाकरैः उच्यते इदानीं घटः यदा गृह्यते अत्र प्राक्काले घटो नासीत् इति अभाव बुद्धिः कथं भवति घट अनुपलब्धिः भवति इति वक्तव्यं घट अनुपलब्धिः कुत्र अस्ति घटस्तु गृह्यमाणः किल इति चेत् उच्यते सत्तामात्रेण ज्ञानाभावः ज्ञेयाभावं बोधयति इति सम्यक् उक्तम् इदं तु भाट्टमतम् सत्तया अनुपलब्धि ज्ञानाभावः अनुपलब्धिः सत्तया अभाव ज्ञेयाभावं अभावं बोधयति इति तु स्वीक्रियते ज्ञेयाभावं नाम ज्ञेयस्य घटस्य अभावं बोधयति इत्यत्र विप्रतिपत्तिः नास्ति अस्त्येव तु अधुना दृश्यमानस्यापि घटस्य प्राक्काल संबंध गोचर योग्य ज्ञान अनुदयः इदानीं घटः गृह्यते किल घट अनुपलब्धिः कथं वक्तुं शक्यते अयमेव भवतां प्रश्नः तत्र वदति इदानीं घटः गृह्यतां प्राक्काल संबंधः योग्यः प्राक्काल संबंध गोचर योग्य ज्ञान अनुदयः अयं घटः इदानीं दृश्यते प्राक्काल संबंधितया अयं घटः न ज्ञायते किल घटः अतः प्राक्काले नासीत् इति किल अस्माभिः प्राक्काल संबंध प्राक्काले अयं घटः नासीत् इति किल अस्माभिः ज्ञायते तदेव वदति प्राक्काल संबंध गोचर योग्य ज्ञान अनुदयः प्राक्काल संबंध गोचर विषयक योग्य ज्ञानस्य अनुदयः अवगम्यते वा तत्र अयं घटः इदानीं तु दृश्यते गृह्यते प्राक्काल संबंधितया अयं घटस्तु न गृह्यते किल कश्चन वर्तते तस्य वयः 50 भवति तस्य तु 20 वयसि सः न गृहीतः तत्संबंध ग्रहणाभावात् तत्संबंधाभावः गृह्यते तत्संबंधाभावः ज्ञायते इति सही प्राक्काल संबंधितया स्मर्तुं योग्यः सन्नपि न स्मर्यते प्राक्काल संबंधितया स्मर्तुं योग्यः सन्नपि योग्य सन्नपि न स्मर्यते न च अवश्यं प्रमाणाभाव एव अभावस्य बोधकः तत्र वदति प्रमाणाभाव एव अभावस्य बोधकः इति निर्बन्धः नास्ति स्मरण ज्ञानस्यापि योग्यत्वे सति अनुदयः अभावं बोधयत्येव पश्यन्तु स्मरणम् अस्ति किल स्मरण ज्ञानस्यापि योग्यत्वे सति अनुदयः स्मरणाख्य ज्ञानस्य
स्मर्तुं योग्यं वर्तते चेदपि स्मरणं न जायते चेत् अभावः बोध्यते। न किंचित् अवेदिशं सुखम् अहम् अस्वाप्सम्। प्राक्काल संबंधितया स्मर्तुं योग्यः सन्नपि न स्मर्यते। न च अवश्यं प्रमाणाभावः एव अभावस्य बोधकः। प्रमाणस्य अभावः एव अभावस्य बोधकः इति न। स्मृतिः प्रमितिः नास्ति। अत्र प्रमाण इति पुनः पुनः उच्यते। प्रमाणशब्दः प्रमितिपरः। प्रमित्यभाव एव वक्तव्यः इति न निर्बन्धः। स्मरणाभावोऽपि तत्र स्मरणज्ञानस्यापि योग्यत्वे सति अनुदयः। तत्र स्मरणं योग्यं भवति तथापि स्मरणं न जायते। अभावं बोधयत्येव। तेन सम्प्रति दृश्यमानोऽपि घटः यदि प्रागपि आसीत् ततः अवश्यं तत्र स्थितेन प्रमितः स्यात्। इदानीं घटः दृश्यते। प्रागपि यदि अयं घटः अभविष्यत् आसीत् अवश्यं तत्र स्थितेन प्रमितः स्यात्। प्रमितश्च अधुना स्मर्तव्यः स्यात्। एवं सत्यपि न स्मर्यते। सोऽयं स्मर्तव्य विषय स्मरण अनुदयः सम्प्रति विद्यमानः सम्प्रतितनं प्राक्कालीन अभाव विषयं विज्ञानं जनयति इति न किंचित् अनुपन्नम्। तत्र स्मर्तव्यत्वे सति अस्मरणात् स्मरणं स्मर्तव्य पदार्थ विषयक स्मरण अनुदयः प्राक्कालीन अभाव विषयं ज्ञानं जनयति। एवमस्ति किल। तत्र उदाहरणं सुखमहमस्वाप्सम् इत्यत्र न किंचित् अवेदिशम् इति उच्यते। तत्र सुषुप्तिकाले अनेन बहु अनुभूतं स्यात्। कुतः तत्र किमपि नानुभूतम् इत्युच्यते। कुतः न किंचित् तत्र अनुभूतम् इत्युच्यते इति चेत् तत्र दोषः कोऽपि नास्ति। तत्र स्मर्तव्यत्वे सति अस्मरणं तत्र अनुमानम् उच्यते। स्मर्तव्यत्वे सति अस्मरणात् सुषुप्तौ किमपि नानुभूतम् इति अनुमानप्रयोगः उच्यते। अत्र तु एते अनुपलब्ध्यैव ग्रहीतुं शक्यते इति वदन्ति। घटः दृश्यते। अयं घटः पूर्वमपि यदि आसीत् तर्हि स्मर्येत, परन्तु न स्मर्यते। अतः स्मरणाभावः सत्तया प्राक्कालीन घटाभावं साधयति इति वदति। भाष्ये च प्रमाणाभाव शब्दः स्मरणाभावस्यापि उपलक्षणार्थः। तथा वार्तिकेऽपि तत्र वार्तिकमपि तथैव भवति। प्राभाकरमुदानुवादेऽपि तत्र वार्तिकम् उदाह्रियते आचार्य। न, इदं वार्तिकं नास्ति। इदं तु भाट्टमतम्। उच्यते इत्यारभ्य भाट्टमतम्। परन्तु ननु इत्यारभ्य प्राभाकरः अनुपलब्धेः प्रमाणान्तरत्वं खण्डितवान्। उच्यते इत्यनेन यत्र घटः दृश्यते तत्र प्राक्कालीन घटसम्बन्धाभावः अनुपलब्ध्यैव गृह्यते स्मरणाभावेन। ननु न सत्तामात्रेण तदुप मध्ये कश्चन वाक्यविशेषः वर्तते। यद्वा प्रमाणस्य स्मरणफलत्वात् तदभावोऽपि फलतः प्रमाणाभाव एवेति शक्यते वक्तुम्। अत्र अभावोऽपि प्रमाणाभाव इति भाष्यमस्ति। तत्र प्रमित्यभावः किल उक्तः, स्मरणाभावस्तु नोक्तः किल। स्मरणं न प्रमाणम् इति चेत् तत्र वदति प्रमाणस्य फलमेव स्मरणं। प्रमाणं प्रथमतः प्रमिति प्रथमतः भवति, अनन्तरं स्मरणं भवति। प्रमाणस्य स्मरणफलत्वात् तदभावोऽपि फलतः प्रमाणाभाव एवेति शक्यते वक्तुम्। अतः प्रमाणाभाव शब्देन स्मरणाभावोऽपि ग्रहीतुं शक्यते इति। ननु न सत्तामात्रेण योग्यानुपलब्धेरभावबोधकत्वं युक्तम्। तत्र उच्यते योग्यानुपलब्धिः अभावं बोधयति इति भवता उक्तम्। योग्यानुपलब्धिः अभावं बोधयति इति कथनम् अयुक्तं। सत्तामात्रेण सत्यामपि तस्यां योग्यानुपलब्धिः वस्तुतः वर्तते। कदाचित् अभावबुद्धिः न जायते। योग्यानुपलब्धिः नास्ति चेदपि अभावबुद्धिः जायते। योग्यानुपलब्धिः नेत्रवत्
सत्ता मात्रेण अभाव बुद्धिं जनयति चेत् योग्यानुपलब्धि सत्ता मात्रेण अभाव बुद्धिं जनयति इति चेत् तर्हि दोषः उच्यते। सत्यामपि तस्यां कदाचित् अभाव बुद्धि अनुदयात् तत्र अभाव बुद्धिः जायते। अभाव बुद्धि योग्यानुपलब्धिः वस्तुतो वर्तते तथापि अभाव बुद्धिर्न जायते। कदाचित् योग्यानुपलब्धिः वस्तुतो नास्ति तथापि अभाव बुद्धिर्जायते। उदाहरणं तथा हि यः अंगुलीयक बुभुत्सया ससन्तमस अपवर्क देशं हस्ताभ्यां सर्वतः परामृष्टवान्। तत्र प्राचीनकाले तु तत्र तमः एव सर्वदा आसीत्। एतादृश सौकर्यं तु नासीत् किल। इदानीं तु दीपं विना वयं भवितुमेव न शक्नुमः। दीपं विना भवितुमेव न शक्नुमः किल। जैनाः सन्यासिनः सायंकाले भोजनं कुर्वन्ति चेत् रात्रौ भोजनं न कुर्वन्ति। ते तत्र विद्युत् उपयोगं न कुर्वन्ति। टैब सेल फोन इत्यादिकं सर्वथा नोपयुञ्जते। विद्युत् व्यजनस्य अधः न तिष्ठन्ति। विद्युत् दीपस्य उपयोगं मध्याह्नेऽपि न कुर्वन्ति। तर्हि रात्रौ किं कुर्वन्ति इत्युक्ते रात्रौ किमपि न कुर्वन्ति। रात्रौ किमपि जलपानमपि न कुर्वन्ति। तमसि एव भवन्ति। मया पृष्टं तथा सति कार्याणि कथं कुर्युः। तत्र उक्तमस्ति अस्माभिः रात्रौ किं कार्यं क्रियते, किमपि कार्यं न क्रियते। यदि कश्चन पदार्थः ग्राह्यश्चेत् बाह्य दीपः भवति किल। चन्द्रस्य दीपः न वीथ्याः दीपः। चन्द्रदीपः चन्द्रस्य प्रकाशः आगच्छति तद्वारा क्रियते। प्रायः चन्द्रस्य दीपः प्रकाशः अपि न भवति बहुदिनानि। अस्माकम् अभ्यासः वर्तते तद्रीत्या पदार्थानां ग्रहणं क्रियते इत्युक्तं। तदेव वदति अपवर्कदेशः ससन्तमसः अत्यन्तम् अन्धकारेण युक्तः अपवर्गदेशः। तत्र अयम् अंगुलीयक बुभुत्सया अंगुलीयकं कुत्र अस्ति इति ज्ञातुम् एवं हस्तप्रसारं करोति। सर्वत्र परामर्शं करोति। कुत्र अंगुलीयकम् अस्ति इति। तत् सर्वोऽपि देशः परामृष्टः। वस्तुतः योग्यानुपलब्धिर्जाता, परन्तु तस्य सन्देहः वर्तते। हस्तं सर्वत्र प्रसारितवान्, योग्यस्य अंगुलीयकस्य उपलब्धिः न जाता। योग्यानुपलब्धिः वस्तुतः वर्तते, परन्तु तस्य कश्चन सन्देहः वर्तते। अहं तावत् हस्तं प्रसारितवान्, हस्तं प्रसार्य मया प्रयत्नः कृतः, तथापि कश्चित् देशः मया न परामृष्टो वा इति सन्देहः वर्तते एव। प्रकाशो नास्ति किल। कोऽपि प्रदेशः मया त्यक्तः स्यात्। किं सर्वो देशः परामृष्टः, किं वा कश्चित् देशः न परामृष्टः अपि स्यात् इति सन्दिहानः। योग्यानुपलब्धेः अनिश्चयात् योग्यानुपलब्धिः भवति। योग्यानुपलब्धेः अनिश्चयात् सत्यापि तस्यां नाङ्गुलीयकस्य अभावम् अवधारयति। मम योग्यानुपलब्धिः वर्तते इति निश्चयः तस्य नास्ति। यतः कः देशः त्यक्तः, कश्चन देशः त्यक्तः, कश्चन देशः न त्यक्तः इति संशयः तस्य अस्त्येव। कश्चन देशः त्यक्तः स्यात् इति संशयः अस्त्येव। कदाचित् तु सर्वतः अपरामृश्यापि, कदाचित् किं करोति, सर्वदा परामर्शं न करोति। सर्वतः परामृष्टमिति भ्रान्त्या योग्यानुपलब्धिं निश्चित्य असत्यामेव तस्यां भ्रान्त्या अंगुलीयकस्य अभावम् अवधारयति। एवमपि अस्ति। इदं तु बहुशः वर्तते। पिता वदति पुत्रस्य सविधे तत्र गच्छतु ग्रामे, इदानीम् अत्र तु नास्ति, ग्रामे तस्मिन् गृहे ते आगताः वा पश्यतु इति चेत् अयं किं करोति, किञ्चित् दूरं गच्छति, तद् द्वारे पश्यति। अन्तः गत्वा तत्र या स्त्री वर्तते तस्याः सविधे न पृच्छति किं भवत्याः पतिः आगतो वा इति न पृच्छति। द्वारे एवं पश्यति। वेगेन आगत्य पितुः सविधे वदति सः महाभागः नागतः, झटिति वदति। वस्तुतः योग्यानुपलब्धिर्नास्ति तत्र। योग्यानुपलब्धिं निश्चित्य वदति ते महाभागाः नागताः इति वदति। ग्रामेषु तथा भवति। ग्रामेषु तत्र औपासनं कुर्वन्ति किल।
स्थालिपाकः क्रियते प्रतिपदि स्थालिपाकः कर्तव्यः पुनः कश्चन ब्रह्म अपेक्षितः तर्हि सः अस्ति वा आगतो वा पश्यतु इत्युक्तौ द्रष्टव्यं किल अत्रैव दृष्ट्वा सः नास्ति इति वदति असत्यामपि तस्यां योग्यानुपलब्धौ असत्यामपि भ्रान्त्या अङ्गुलीयकस्य अभावम् अवधारयति अङ्गुलीयकविषये उच्यते तस्मात् तावद्दूरं किमर्थम् अङ्गुलीयकम् इत्युक्तं तत्र साक्षात् हनुमान् लङ्कायां गतवान् सर्वत्र अटितवान् तत्र सीता अत्र नास्ति इति निश्चितवान् वा तथापि निश्चितवान् पूर्वं सीता अत्र नास्ति कदाचित् हता स्यात् इत्यादिकं निश्चितम् अतः योग्यानुपलब्धेः निश्चयः अपेक्षितः योग्यानुपलब्धेः सत्तया कारणत्वं नास्ति इति प्रश्नः चलति तस्मात् ज्ञाततयैव योग्यानुपलब्धिः अभावज्ञानकारणम् अभिवगन्तव्यम् तर्हि अनवस्था भवति किल न च अनवस्था तथा च अनवस्था प्रसङ्गः तस्मात् स्वसंवेद्य तन्मात्र संविदेव दृश्यस्य प्रतियोगिनः अभावः न तत्त्वान्तरम् अतः स्वसंवेद्य तन्मात्र संविदेव दृश्यस्य प्रतियोगिनः अभावः न तत्त्वान्तरम् इति तत्र तस्मात् स्वसंवेद्य तन्मात्र संविदेव स्वसंवेद्य भूतले घटो नास्ति इत्यत्र भूतलमात्र संविदेव दृश्यस्य प्रतियोगिनः अभावः घटाभावो नाम भूतलमात्र ज्ञानं च स्वसंवेद्यं भवति स्वप्रकाशं भवति प्राभाकरः वदति अतः अभावो दृश्यस्य प्रतियोगिनः अभावो नाम भूतलमात्र ज्ञानं न तत्त्वान्तरम् अभावः अन्यत् तत्त्वं नास्ति ननु च अभाव अनङ्गीकारे अभावः यदि नाङ्गीक्रियते तर्हि तन्मात्रधीरपि न कदाचित् निरूपयितुं शक्यते अभावः यदि नाङ्गीक्रियते तर्हि तन्मात्रधीरपि न कदाचित् निरूपयितुं शक्यते अभावो यदि नाङ्गीक्रियते तदा तन्मात्रधीरपि नाम पूर्वम् उक्तं किल मात्रशब्दस्य कोऽर्थः भूतलमात्र ज्ञानम् इति भवता उच्यते मात्रशब्दस्य कोऽर्थः मात्रशब्दस्तावत् अभावघटितार्थकः वर्तते मात्रशब्दः अभावघटितार्थकः वर्तते मात्रशब्दः अभावघटितार्थकः वर्तते ज्ञातं वा एवञ्च मात्र इति शब्दः त्वया प्रयुज्यते चेत् त्वया अभावः अङ्गीकृतः इत्यर्थः ननु च अभाव अनङ्गीकारे तन्मात्रधीरपि न कदाचित् निरूपयितुं शक्यते न च भूतलधीरेव तन्मात्रधीः भूतलज्ञानमेव भूतलमात्रज्ञानम् इति वक्तुं न शक्यते संसृष्टधियोऽपि तन्मात्रतापातात् पूर्वमे उक्तं किल घटविशिष्टभूतलज्ञानम् अपि भूतलज्ञानमेव तद् भूतलमात्रज्ञानम् इति वक्तुं शक्यते वा तत्रापि भूतलावभासात् अतः घटादि वेदनाभावे सति या भूतलबुद्धिः इति वक्तव्यं तर्हि अभावः अङ्गीकृतः एवञ्च ज्ञानाभाव अङ्गीकारात् अभाव अपन्नवः अनर्थकः अभाव अपन्नवः अनर्थकः अपन्नवः इति शब्दः छादन पर्यायः अलङ्कारेषु अपन्नवालङ्कारः इति वर्तते तस्य उदाहरणम् इदानीं मया न ज्ञायते परन्तु अपन्नवालङ्कारः इति वर्तते अपन्नवो नाम छादनं कथं तर्हि एतत् निरूपयितव्यं तदभिधीयते अस्तु योग्यानुपलब्धिः कारणम् इत्युक्तं योग्यानुपलब्धिः कारणम् इत्युक्तं परन्तु योग्यानुपलब्धिः सत्तया कारणं वा न वा इति प्रश्नः योग्यानुपलब्धिः सत्तया कारणम् इति सिद्धान्तिना उक्तं परन्तु सत्तया कारणं न इति पूर्वम् उपपादितं वर्तते तर्हि प्रश्नः भवति योग्यानुपलब्धिः सत्तया कारणम् इत्युच्यते परन्तु तद् व्यभिचरति सत्तया कारणम् इति वक्तुं न शक्यते अङ्गुलीयकदृष्टान्ते व्यभिचारः उक्तः सत्तया कारणम् इति वक्तुं न शक्यते ज्ञाततया कारणम् इत्युक्तौ अनवस्था भवति प्राभाकरमत आश्रयणमपि न क्रियते तर्हि किं कर्तव्यम् इति चेत् अभिधीयते घटाद्यभावः अस्ति प्रमेयम् घटाद्यभावः प्रमेयं भवति योग्य प्रमाण अनुदयश्च तस्य सत्तामात्रेण इव नेत्रादिवत् बोधकः न ज्ञातव्यतया
यतः अनवस्था स्यात् योग्य प्रमाण अनुदयः सत्तामात्रेणैव नेत्रादिवद् बोधकः न ज्ञाततया स्वरूपसती अनुपलब्धिरेव स्वरूपसती अनुपलब्धिरेव अत्र स्वीक्रियते स्वरूपसती अनुपलब्धिरेव स्वीक्रियते परन्तु अनवस्था न भवति ज्ञाततया चेत् अनवस्था भवति तर्हि अंगुलीयक दृष्टान्तः उक्तः किल तत्र वदति यत्तु सत्यापि योग्यानुपलब्धौ अभावानवधारणम् असत्यांच योग्यानुपलब्धौ अवधारणमिति चेत् इदं तु अत्यन्तं मुख्यं तत् योग्यत्वाज्ञानकृतं योग्य अनुपलब्धिः इत्यस्ति किल योग्यता विशिष्ट अनुपलब्धिः इत्युच्यताम् अथवा योग्यस्य अनुपलब्धिः इति वा उच्यताम् अनुपलब्धिः सत्तामात्रेण कार्यकारिणी भवति योग्यतायास्तु ज्ञानम् अपेक्षितं तत्तु योग्यत्व अज्ञानकृतं योग्यानुपलम्भो हि कारणं तत्र योग्यत्वं ज्ञाततयैव कारणं न सत्तामात्रेण योग्यत्वं तु ज्ञातव्यमेव वर्तते अनुपलब्धिः सत्तामात्रेण कारणं ततः सदैव योग्यत्वं कदाचित् अज्ञातं न अभावम् अवधारयति कदाचित् तु अविद्यमानमेव योग्यत्वं भ्रान्त्या निश्चित्य अभावम् अवधारयति उपलब्ध्यभावस्तु सन्मात्रतया कारणं न ज्ञाततया तेन न अनवस्थापत्तिरिति सर्वम् अवधातं स्पष्टमस्ति योग्यानुपलब्धिरित्यत्र योग्यत्वस्य ज्ञानम् अपेक्षितम् अनुपलब्धेः ज्ञानं नापेक्षितम् अनुपलब्धेर्ज्ञानं तु नापेक्षितम् अतः अस्ति अभावाख्यं प्रमेयम् अभावाख्यं प्रमेयम् अस्त्येव न च तत् ऐन्द्रियकम् इदम् अभावाख्यं प्रमेयम् ऐन्द्रियकं नास्ति इंद्रिय व्यापाराभावेपि तज्ञान उत्पत्ति दर्शनात् इदम् अभावाख्यं प्रमेयम् ऐन्द्रियकं न भवति इंद्रिय व्यापाराभावेपि तज्ञान उत्पत्ति दर्शनात् इंद्रिय व्यापारः नास्ति चेदपि अभावज्ञानं जायते किल तज्ञान नाम न च तत् ऐन्द्रियकम् अभावज्ञानम् ऐन्द्रियकं न भवति इंद्रिय व्यापाराभावेपि तज्ञान तच्च तत् ज्ञानञ्च तज्ञान तच्च तत् ज्ञानञ्च तज्ञान तज्ञानोत्पत्ति दर्शनात् इति वक्तव्यं परन्तु अनिल नास्ति तत्र त्यदादीनां सूत्रमस्ति तच्च ज्ञानञ्च समीचीनं तत्र तु द्वन्द्वः भवति क्लेशः भवति तच्च तत् ज्ञानं तज्ज्ञानं भवति अग्निहोत्रादितु तत्कार्यायैव तद्दर्शनात् सूत्रं तच्च तत् कार्यम् इति विग्रह तस्य कार्यम् इति न विग्रहः नास्ति अत्र तज्ज्ञानोत्पत्ति अभावज्ञानं जायते यः अहनि प्रातः काले गृहे अवस्थितः मध्यन्दिन समये पृच्छते किम् अस्मिन् गृहे प्रातः काले माथुरः कश्चित् पुरुषः शुक्लवासाः दीर्घतमः लोहितवर्णः समागतः इति कश्चन अहनि प्रातः काले गृहे अवस्थितः मध्यन्दिन समये तस्य सविधे पृच्छते अस्मिन् गृहे प्रातः काले माथुरः कश्चित् पुरुषः शुक्लवासाः दीर्घतमः लोहितवर्णः समागतः इति माथुराः तु अत्यन्तं सुन्दराः भवन्ति व्रजभूमौ ये भवन्ति ते माथुराः ते तु सुन्दराः भवन्ति इदानीमपि इति काचित् प्रसिद्धिः वर्तते इति सः तदानीमेव योग्यस्मरण अनुदयात् इदानीं चिन्तयति सः आगतो वा इति चिन्तयति सः यदि आगतः मया यदि सः अदृश्यत यदि सः मया अदृश्यत तदानीं तावत् मया इदानीं स्मर्येत योग्यस्मरण अनुदयात् तस्य अभावं प्रातःकालीनम् अवधारयति विनैव इंद्रिय व्यापारेण इंद्रिय व्यापारः कः अस्ति इदानीम् उपविश्य सः प्रातःकाले चत्वरे गृहे माथुराभावम् अवधारयति इंद्रियस्य कोऽपि व्यापारः तत्र नास्ति इदानीम् अयं तत्र नास्ति प्रातःकाले तत्र उपाविशत् इदानीं तु नास्ति न च प्रातरवगतः अभावः तदा स्मर्यते इति वाच्यं प्रातः अभावः अवगतः
इदानीं स्मर्यते इति उच्यतां। तेन किं भवति? स्मरणं भवति। माथुरस्य तदानीं कथञ्चिदपि बुद्धौ अनारोहात्। इदानीं किल पृच्छति अयं माथुरः प्रातः आगतो वा इति पृच्छति। प्रातः काले माथुराभावः अवगतो वा? माथुरस्य प्रतियोगिनः प्रातः काले ज्ञानमेव नास्ति। इदानीं कश्चन पृच्छति माथुरः प्रातः आगतो वा इति। प्रतियोगिनः माथुरस्य तदानीं कथञ्चिदपि बुद्धौ अनारोहात्। अबुद्धिस्थे च प्रतियोगिनी भावे तदभावज्ञानासम्भवात्। प्रतियोगिनी बुद्धिस्तश्चेदेव अभावज्ञानं भवति। अभावज्ञानं भवति। अवगतं वा? एवञ्च यत्रापि इदानीमेव अनुपरत इन्द्रियव्यापारेण इव सन्निहितदेशकालवर्ती अभावः प्रतीयते। तत्रापि योग्यज्ञान अनुदयस्यैव क्लुप्तसामर्थ्यस्य कारणत्वसम्भवादनेन्द्रियस्य कारणत्वं कल्पयितुं शक्यम्। इदानीं पश्यतु, किम् उदाहरणम् उक्तं? माथुरः प्रातः आगतो वा इति पृष्टवान्। तत्र किम् उक्तं? माथुरः मया दृष्टश्चेत् स्मर्येत, योग्यस्मरणाभावात् माथुरः नागतः, प्रातःकालीन अभावम् अवधारयति अनुपलब्ध्या। तत्र इन्द्रियव्यापारस्य अपेक्षा नास्त्येवेत्युक्तम्। यत्र तु इन्द्रियव्यापारः अनुपरतः अस्माकं पुरतः भूतलं वर्तते, अस्मिन् भूतले घटः नास्ति इति बुद्धिर्जायते। अत्र इन्द्रियव्यापारस्तु वर्तते अनुपरतः। तत्रापि इन्द्रियव्यापारस्य कारणत्वं नास्ति इति वक्तव्यम्, अन्यथा सिद्धत्वं वक्तव्यम्। कुत्रचित् इन्द्रियव्यापारं विनापि अनुपलब्ध्या अभावज्ञानं जायते इति चेत् इन्द्रियव्यापारस्य कारणत्वं नास्ति। इन्द्रियव्यापारः अन्यथा सिद्धः। तस्मान्न प्रत्यक्षः अभावः नापि अनुमेयः। अभावः अनुमेयः इत्युच्यताम्। अज्ञातेन केनचित् लिङ्गस्य सम्बन्धग्रहणासम्भवात्। अज्ञातेन तेन अज्ञातेन अभावेन साध्यम् अभावश्चेत् केनचित् कस्यचित् लिङ्गस्य व्याप्तिग्रहणम् अपेक्षितं किल? कस्यचित् लिङ्गस्य व्याप्तिग्रहणम् अपेक्षितम्। अज्ञातेन तेन कस्यचित् लिङ्गस्य सम्बन्धग्रहण असम्भवात्। ज्ञातं वा? व्याप्तिज्ञानम् अपेक्षितं। व्याप्तिज्ञानं विना अनुमानं कथं भवति? यदत्र कैश्चित् उच्यते दृश्यस्य सत्ता दर्शन व्याप्ता, तेन व्यापकीभूत दर्शन निवृत्त्या व्याप्यस्य दृश्यस्य निवृत्तिः अवसीयते इति तत् निरस्तम्। नैयायिकाः अपि वदन्ति इदं। दिनकरीये अनुपलब्धिवादे पंक्तिः एतादृश्ये वर्तते। दृश्यस्य सत्ता दर्शन व्याप्ता, दृश्य पदार्थस्य सत्ता तावत् दर्शनेन व्याप्ता। पश्यतु, घटः दृश्य पदार्थः। घटः वर्तते चेत् अवश्यं दर्शनं भवति। अत्र प्रश्नः, घटः वर्तते चेत् अवश्यं दर्शनं भवति वा? तत्र सर्वे पदार्थाः सर्वदा दृश्यन्ते इति नास्ति। कथमस्य अभिप्रायः इति चेत् दृश्यस्य पदार्थस्य सत्ता दर्शनव्याप्ता नाम तादृश सामग्री विशिष्ट सत्ता। दर्शनयोग्य इति नास्ति। योग्य न सामग्री। इदानीं कश्चन घटः अस्ति, घटः वर्तते चेत् अवश्यं दृश्येत। घटः वर्तते चेत् अवश्यं कथं दृश्येत इति चेत् दर्शनसामग्री विशिष्ट घटसत्ता दर्शनव्याप्या इति। व्यापकीभूत दर्शन निवृत्त्या व्याप्यस्य दृश्यस्य निवृत्ति नाम कारणांतर समवधाने सति दृश्यस्य सत्ता दर्शन व्याप्या। इदानीं दर्शनं नास्ति चेत् कारणांतर समवधानम् अस्ति चेदपि दृश्यं नास्ति इत्येव ज्ञातव्यम् इति तद् निरस्तम्। तत्र वदति व्यापकनिवृत्त्या व्याप्यनिवृत्तिम् अनमिमानेन अवश्यं दृष्टान्तधर्मिषु निवृत्तिद्वयम् अवगम्य तयोश्च नियमम् अवधार्य साध्यधर्मिणि पक्षे च साधनभूतां दर्शननिवृत्तिं केनचित् प्रमाणेन अवगतस्य ततः दृश्यनिवृत्तिः अनुमातव्या। निवृत्तेश्च अभावात्मिकायाः न प्रत्यक्षेण ग्रहणं संभवति। निवृत्त्यन्तरेण तदनुमाने तदपि निवृत्तिरूपत्वात् निवृत्त्यन्तरेण अनुमातव्यं तदपि तथेति अनवस्थापत्तिः। व्यापक निवृत्त्या व्याप्य निवृत्तिं भवान् अनिमिनोति, वह्नि निवृत्त्या धूम निवृत्तिम् अनिमिनोति। वन्यभावेन धूमाभावः अनिमीयते। व्यापक निवृत्त्या व्याप्य निवृत्तिम्
अनिमिमानेन त्वया अवश्यं दृष्टान्त धर्मिषु निवृत्तिद्वयम् अवगम्य पश्यतु अत्र वह्निर्नास्ति अत्र धूमोऽपि नास्ति कुत्र हृदये जलहृदादौ वह्निर्नास्ति धूमोऽपि नास्ति इति वक्तव्यं तद्वत् अत्रापि व्यापक निवृत्त्या व्याप्य निवृत्तिः अवगम्यते चेत् अवगम्यते अनिमीयते इत्युच्यते चेत् उभयोः निवृत्त्योः एकत्र दृष्टान्ते नियमः अवगन्तव्यः अनन्तरं साध्यधर्मिणि पक्षे च साध्यधर्मी इति नाम पक्षस्य साध्यधर्मिणि पक्षे दर्शननिवृत्तिः द्रष्टव्या दर्शननिवृत्तिः ज्ञातव्या तया दर्शननिवृत्त्या दृश्यनिवृत्तिः अनुमातव्या एवं किल तर्हि दर्शननिवृत्तिः अभावरूपा इयं दर्शननिवृत्तिः निवृत्त्यन्तरेण अनुमातव्या अभावान्तरेण अनुमातव्या तच्च अभावान्तरम् अन्येन अभावेन अनुमातव्यमिति अनवस्था स्यात् अतः अवश्यं क्वचित् प्रमाणान्तरभूतया अनुपलब्ध्या अभावः प्रत्येतव्यः अतः केवल सत्तया अभावः कुत्रचित् सत्तया अभावस्य कारणत्वं प्रमाणत्वं वक्तव्यं चेत् आदाये उच्यताम् तत्र अभावः अनुमीयते अनुपलब्ध्या अनुमीयते अनुपलब्धिः कथम् अनुमीयते अनुपलब्ध्यन्तरेण अनुमीयते इत्युच्यते चेत् अनवस्था भवति ताम् अनवस्थां वारयितुं कुत्रचित् समाप्तिः वक्तव्या समाप्तिः कुत्रचित् वक्तव्या तर्हि प्रथमतः एव समाप्तिरुच्यताम् अनुपलब्धिः सत्तया प्रमाणं भवति इत्युच्यताम् प्रमिते च तस्मिन् पश्चात् भवतु अनुमानं सिद्धं तावत् अभावस्य प्रमाणान्तरत्वं ज्ञातं वा अभावस्य प्रमाणान्तरत्वं सिद्धम् एतावत् जातं शब्द उपमान अर्थापत्तयस्तु नाशङ्कनीया एव अनुपलब्धिः शब्दे अन्तर्भवति वा उपमाने अन्तर्भवति वा अर्थापत्तो अन्तर्भवति वा इति प्रश्न एव न कर्तव्यः अतः सिद्धं षष्ठं प्रमाणम् एतावन्त्येव च प्रमाणानि षडेव प्रमाणानि यत्तु अधिकं संभवाख्यं प्रमाणं सहस्रादि संख्यया अवयवभूत शतादि संख्यावगतिः अस्ति किल अस्य सविधे सहस्ररूप्यकाणि सन्ति इत्युक्तौ शतरूप्यकाणि सन्ति इति प्रश्नः भवति वा न भवति अवयवभूत शतादि संख्यावगतिः आढक प्रमाणेन अवयव कुडव परिमाण अवगतिः कैश्चिदिष्यते तत्र वदति तद् अविनाभाव निमित्तत्वाद् अनुमानमेव अयं 50 रूप्यकवान् शतरूप्यकवत्वात् अयं 50 रूप्यकवान् तदधिक शतरूप्यकवत्वात् यः यदधिक रूप्यवान् सः तद्वान् इति अनुमानं तत्र उच्यते वटे वटे वैश्रवणः इत्यादिकं च ऐतिह्यं प्रमाणमेव न भवति निर्णयाभावात् वटे वटे यक्षः वर्तते इह वटे वैश्रवणः वैश्रवणो नाम कुबेरः वटवृक्षे कुबेर तत्र वैश्रवणः वर्तते इति वदन्ति एतादृश बहूनि ऐतिह्यानि वर्तन्ते बहूनि ऐतिह्यानि आचार्याणां विषयेपि वर्तन्ते अहं तु तत्र तु श्रद्धां न प्रदर्शयामि तत्र आचार्याः एवं कृतवन्तः तत्र इदं सर्वं तौ नाङ्गीकर्तव्यं सर्वथा अप्रमाणमिदं कुतः निर्णयः कोऽपि नास्ति यदि प्रामाण्यं स्वीक्रियते आगमे अन्तर्भावः स्वीक्रियते इदानीं मन्दिरं गच्छामः तत्र ऐतिह्यं भवति अत्रैव आचार्यैः वेदान्तोपदेशः कृतः इति इदं प्रमाणम् इदं वाक्यं प्रमाणं कुतः प्रमाणं चेत् अविच्छिन्न मूलतया इदम् ऐतिह्यं प्रवर्तते अविच्छिन्न मूलतया इदम् ऐतिह्यं प्रवर्तते तत् प्रमाणम् अन्यानि ऐतिह्यानि तथा प्रमाणानि न भवन्ति तर्हि इदं शब्दे अन्तर्भवति इदानीं कश्चन वदति अत्र श्रीरङ्गक्षेत्रे अत्रैव एवं तत्र भगवान् किञ्चित् कालम् आसीत् कलापकालः इत्युच्यते युद्धकाले अत्र यदा युद्धकालः न कलापकालः यदा तु तत्र तुरुष्क आक्रान्तिः आसीत् तत्र भगवान् अत्र आसीत् इत्युच्यते इति मन्यता तत्र तु ऐतिह्यं प्रमाणं कुतः अविच्छिन्नमूलत्वात् परन्तु ऐतिह्यं पृथक् प्रमाणं नास्ति प्रथमतः कश्चन पुरुषः दृष्टवान् किल
तद्दर्शनमूलकत्वात् दर्शनं प्रमाणं प्रथमदर्शनं प्रमाणम् अथवा प्रथमतः कश्चन उक्तवान् किल आप्तः दृष्ट्वा तद्वाक्यं प्रमाणम् इति स्वीकर्तव्यम्। प्रातिभाख्यमपि प्रमाणं कैश्चित् इष्टं। श्वस्ते भ्राता आगन्ता प्रतिभा प्रातिभं ऋषीणां ज्ञानम् इत्युच्यते। ऋषीणां ज्ञानं प्रातिभं ज्ञानं। श्वस्ते भ्राता आगन्ता इति वदति तत् प्रमाणं नास्ति, किन्तु तत्तु लिङ्गाद्याभासजम् अनिश्चायकत्वेन अप्रमाणम्। अनिश्चायकत्वेन अप्रमाणम्, निश्चायकं न भवति। श्वस्ते भ्राता आगन्ता प्रातिभं ज्ञानं किं ज्ञायते वा? इदानीं बहवः सन्ति किल धनसम्पादनार्थम् उपविश्य किमपि वदन्ति। तत्र 10 विषयाः उच्यन्ते चेत् एकः फलति। यः विषयः फलति, यस्य विषयः फलति सः किं करोति? बहूनां सविधे वदति। सः तावत् अन्यान् चोदयति, अन्येपि आगच्छन्ति। एवं तत्र धनं पूर्णं भवति। नवजनानां यद् न जातं ते बहिः न वदन्ति। मया धनं दत्तं न जातम् इति बहिः कथयितुं तेषां किञ्चित् अपमानः भवति। ते न वदन्ति। इदमेव प्रातिभं ज्ञानं। तद् निश्चायकं न भवति। कदाचित् श्वः भ्राता आगच्छति, कदाचित् नागच्छत्यपि। अतः यद् काश्यपीयैः प्रतिभागम्यं ऋषीणां धर्माधर्मत्वम् आश्रितं तद् असारं। काश्यपीयाः नाम वैशेषिकाः। वैशेषिकैः प्रतिभागम्यं ऋषीणां धर्माधर्मत्वम् इति। ऋषयः धर्मम् अधर्मञ्च प्रतिभया गृह्णन्ति इति वैशेषिकाः उक्तवन्तः। धर्माधर्मयोः विषये ऋषीणां प्रत्यक्षम् अस्ति इत्युक्तम्। एवं किल उच्यते सर्वैः धर्माधर्म प्रत्यक्षम् अस्ति योगिनाम् इति किल वदन्ति प्राभाकराः। तद् एतैः न स्वीक्रियते। अनिश्चायकत्वात् लोकप्रसिद्धिरपि प्रत्यक्षाद्यन्तर्गतैवेति न प्रमाणान्तरम्। लोकप्रसिद्धिः इति किञ्चित् प्रमाणमस्ति। लोकप्रसिद्धिः तद् प्रत्यक्षादिषु अन्तर्भवति। लोकप्रसिद्ध्या इदं ज्ञायते इत्युच्यते। लोकप्रसिद्धिः इति पृथक् कश्चन पदार्थः न। लोकप्रसिद्धिः इति पृथक् कश्चन पदार्थः नास्ति। ज्ञायते वा? लोकप्रसिद्ध्या इदं ज्ञातम् इत्युच्यते। लोकप्रसिद्धिरिति किञ्चित् नास्ति किल। कस्यचित् प्रत्यक्षं वा भवतु, कस्यचित् अनुमानं वा भवेत्। तथा च भगवद्रामायणम् इति प्रयोगः अत्रैव वर्तते। अस्माभिस्तु रामायणम् इत्युच्यते, श्रीमद् रामायणम् इत्युच्यते। भगवद् रामायणम् इति अत्र प्रयुक्तमस्ति। भगवत् च तत् रामायणं पूज्यम् इत्यर्थः। पूज्यं रामायणं। रामषड्युक्तयो लोके याभिः सर्वो न दृश्यते इति। राम षड्युक्तयः लोके सन्ति, याभिः युक्तिभिः सर्वः अनुदृश्यते इति। इदं वाक्यं प्रमाणषट्कस्य उपपादकं भवति इति उच्यते। एवं तत्र 6 प्रमाणानि निरूपितानि। इतः परं शास्त्रमेव गम्यते। शास्त्रं गम्यते, परन्तु शब्दविचारे बहवः शब्दविचारप्रकरणे बहवः स्फोटवादः वर्तते। शब्दनित्यत्वविचारः वर्तते किल। तत्रापि बहवः विचाराः सन्ति। प्रमाणविचाराः सन्ति। अनन्तरम् आत्मविचारः वर्तते। वेदापौरुषेयत्वं वर्तते। परन्तु प्रमाणानां विषये निरूपणं तु जातम्। अतः प्रमाणानि न परीक्षितव्यानि तस्य निमित्तपरिष्टिः न इति योजनीयम्। इदानीम् उपवर्षस्य मतं किल अस्माभिरुच्यते।